महालक्ष्मी अश्चक्रपाठ श्रीगणेशा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे गोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमस्तु ते सर्विसरदे सर्वदुष्टै भयङ्करे महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायि मन्त्रमूर्ते सदा देवि महालक्ष्मी नमस्तु ते आद्यन्तर्हिते देवि आद्यशक्ति महेश्वरि योग जययोगसम्भुते महालक्ष्मी नमस्तु ते तूलसूक्ष्महारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नभोस्तुते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मात महालक्ष्मी नभोस्तुते श्वेताम्बराधरे देवी राधालङ्कारभूषिते जगत्सिते जगन्मातौ महालक्ष्मी नमोऽस्तु ते महालक्ष्मीष्टकं स्तोत्रं यः पठे भक्तिमानाः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं दन धनः श्रीकालं यः वटे नित्यं महाशत्रुविनाशनम् महालक्ष्मीरवरे नित्यं प्रसन्ना वरुणाशुभा श्रीरनिशाय नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते अरुडारूढे सर्वपा हरे देवि महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्ट भयङ्करे सर्वदुःख हरे देवि महालक्ष्मी नमस्तु ते सिद्धिमुक्तिप्रदे देवि भक्तिमुक्तिप्रदािनी मन्त्रमुक्ते सदा देवि महालक्ष्मी नमोस्तु आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजययोगसम्पुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारुद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तु ते पद्मसनस्थिते देवी परब्रह्मस्वरूपिणी परमेशे जगन्मातल महालक्ष्मी नमोस्तु ते श्वेष्टं पराधरे देहि नारालङ्कारघोषिते जगत्सिते जगन्मातल महालक्ष्मी नमोस्तु ते महालक्ष्मीष्टतं स्तोत्रापटे भक्तिमानरः रा, सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पटे नित्यं यं महापापविनाशनम् द्विकालं यः पठे नित्यं यं धन समर्मिता त्रिकालं यः पठे नित्यं यं महाशत्रु विनाशनं महालक्ष्मी वरे नित्यं प्रसन्ना वरुणाशुभा श्रीगणेशाय नमः नमस्ते स्तु महामाये श्रीपीके सुरपूजिते कचक्रगदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते वरुणारुणे कोलासुरभयङ्करे सर्वपाप हरे देवि महालक्ष्मी नमोस्तु ते सर्वज्ञ सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःख हरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि क्तिप्रदामि मन्त्रमन्ते सदा देवी महालक्ष्मी नमोस्तुते ते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे जययोग महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापाप हरे महालक्ष्मी नमोस्तु ते पद्मासनास्थिते देवी परब्रह्मस्वरूपिणी परमेशे जगन्मातन् महालक्ष्मी नमोस्तु ते श्वेतं देवी नानालङ्कारभूषिते जगत्सिते जगन्मातन् महालक्ष्मी नमोस्तु ते महालक्ष्मीष्टतं स्तोत्रं यः पठे दक्तिमानला सर्वसिद्धिममाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं यं महापापो द्विकालं यः पठे नित्यं यं धनु धन्यसमर्मिता त्रिकालं यः पठे नित्यं यं महाशत्रु महालक्ष्मीर्वरे नित्यं प्रसन्ना शुभा श्रीधनिशाय नमः नमस्ते स्तु महामाये श्री एके सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्ते ते नमस्ते गरुडारुडे कौलासूरभयङ्करे सर्वपा हरे देवि महालक्ष्मी नमस्तु ते सर्वज्ञ सर्ववरदे सर्वदुष्टभयङ्करे चन्द्रदुःख हे देवि महालक्ष्मी नमोस्तु ते प्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमुक्ते सदा देवि महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि अद्यशक्ति महेश्वरी योगजे न महालक्ष्मी महालक्ष्मीं ते स्थूलसूक्ष्महारुद्रे महाशक्ति महोदरे महापाप हरे महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवि परमब्रह्मस्वरूपिणि परमेशे जगन्मातन् महालक्ष्मी नमोस्तु ते श्वेताम्बराधरे देवि नारालङ्कारभूषिते जगत्स्थिते जगन्मातन् महालक्ष्मी नमोस्तु ते महालक्ष्मीश्च संस्तोत्र यः पटे भक्तिवर्णना सर्वसिद्धिं वह्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं यं महापापविनाशनं द्विकालं यः पटे नित्यं यं धन धन्यसमर्मिता त्रिकालं यः पटे नित्यं यं महाशत्रुविनाशनं महालक्ष्मीर्वरे नित्यं यं प्रसन्ना वरदाशुभा श्रीविषाय नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमस्तु ते सर्वज्ञ सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःख हरे देवि महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आद्यशक्ति महेश्वरे योगजययोगसंस्कृते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारुद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशे जगन्मातर महालक्ष्मी नमोस्तु ते श्रेष्ठम्बराधरे देवी नानालङ्कारदूषिते जगत्सिते जगन्मातन् महालक्ष्मी महा नमोऽस्तु ते महालक्ष्मीश्व संस्तोत्रं यः पठे भक्तिमाण्डलः सस्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यव्यं महापापविनाशिणम् द्विकालं यः पठे नित्यव्यं श्रीकालं यः पठे नित्यं यं महाशत्रुविनाशनम् महालक्ष्मीरवि नित्यं प्रसन्ना वरदाशुभा श्रीदेशाय नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रग्रदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूणे कोणासूरभयङ्करे सर्वपाप हरे देवि महालक्ष्मी नमस्तु सर्वज्ञ सर्ववरदे सर्वदुष्ट भयङ्करे सर्वदुःख हरे देवि महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदा देवि मन्त्रमन्त्रे सदा देवी महालक्ष्मी नमस्तु आद्यन्तरचिते देवि आद्यशक्तिमहेश्वरी योगजययोगसम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारुद्रे महाशक्तिमहोदरे महापाप हरे देवी महालक्ष्मी नमोस्तु पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशे जगन्मन्त महालक्ष्मी नमोस्तु लङ्कारघोषिते जगत्सिते जगन्मातरु महालक्ष्मी नमोऽस्तु ते महालक्ष्मीश्च संस्तोत्रं यः पटे भक्तिमानः सस्वसि राज्यं प्राप्नोति सर्वदा एककाले पटे नित्यं महापापो त्रिकालं पठे नित्यं यं धन धन्य समर्मिता त्रिकालं यः पठे नित्यं महाशत्रुविनाशनम् महालक्ष्मी वरे नित्यं प्रसन्ना वरदाशुभा श्रीगणेशालक्ष्म नमस्ते स्तु महामाय श्रीपि के सुरपूजिते शङ्खचक्रगधा हस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारोणे कोलासूर भयङ्करे देवि महालक्ष्मी नमस्तु ते सर्वज्ञ सर्वदे सर्वदुष्ट भयङ्करे सर सर्वदुःख देवि महालक्ष्मी नमस्तु ते प्रदे सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रपूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते आद्यन्तरहिते देवि आद्यशक्ति महेश्वरी योगजययोगसंस्कृते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारुद्रे महाशक्ति महोदरे महापापहर देवि महालक्ष्मी नमोस्तुते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशे जगन्मातर् महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मातृ महालक्ष्मी नमोस्तु ते महालक्ष्मीश्व संस्तोत्रं व्य पठितभक्तिमानः सर्वसिद्धिमवाप्नोति राज्यं सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पठे नित्यं यं धन धन्य समर्मता त्रिकालं यः पठे नित्यं महाशत्रुर्विनाशनम् महालक्ष्मीवरे नित्यं प्रसन्ना वरदाशुभा श्रीगणेशाय नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमस्तु ते सर्वज्ञ सर्ववर्धे सर्वदुष्टभयङ्करे सर्वदुःख देवी महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रधि देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमस्तु ते आद्यन्तरहिते देवि आद्यशक्ति महेश्वरि योग जययोगसम्भुते महालक्ष्मी नमस्तु ते स्थूलसूक्ष्ममहारुद्रे महाशक्ति महोदरे महापापहरे देवि महालक्ष्मी नमोस्तुते ते पद्मासनस्थिते देवि परब्रह्मस्वरूपि परमेशे जग्मत महालक्ष्मी नमोस्तुते ते देवी देवि जगत्स्थिते जगन्मातौ महालक्ष्मी नमोऽस्तु ते महालक्ष्मीश्वत्रं यमानः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पठे नित्यं धन धन्य समर्मता त्रिकालं यः पठे नित्यव्यं महाशत्रुविनाशनम् महालक्ष्मी वरे नित्यं प्रसन्ना वरदाशुभा श्रीरविषाय नमः नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीलमस्तुते नमस्ते दरुढारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मीलमस्तु ते सर्वज्ञ सर्ववृदे सर्वदुष्ट सर्वदुःख हरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमृते सदा देवि महालक्ष्मी नमोस्तु ते आद्यन्तर्हिते देवि आद्यशक्तिमहेश्वरी योगजययोगसंस्कृते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्महानत्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मातल महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवि नाभालङ्कारदूषिते जगत्स्थिते जगन्मातल महालक्ष्मी नमोस्तु ते महालक्ष्मीष्टं स्तोत्रं यः पठे भक्तिवर्णरा सर्वसिद्धिमाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पठे नित्यं यं धन धान्यसमर्मिता त्रिकालं यः पठे नित्यं यं महाशत्रुविनाशनम् महालक्ष्मी वरे नित्यं यं श्रीगनिशानम नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे दे। सर्वपापहरि देवी महालक्ष्मी नमस्तु ते सर्वज्ञ सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःख हरे देवि महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मी नमस्तु ते देवि आद्यशक्ति महेष्मणि योगजययोगसम्भुधे महालक्ष्मी नमोस्तु स्ूलसूक्ष्महारौद्रे महाशक्तिमहोदरे महापाप हरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपे परमेशे जगन्मातन् महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवि रामालङ्कारभूषिते जगत्स्थिते जगन्मातन् महालक्ष्मी नमोस्तु ते महालक्ष्म्यस्तोत्रं यः पठे भक्तिमानरः सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं यं धन श्रीकालम्यः पठे नित्यं यं महाशोविनाशनं महालक्ष्मीवरे नित्यं प्रसन्ना वरदा शुभा वरदाशुभा श्रीगरिशाय नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासूलभयङ्करे सर्वपाप हरे देवि महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववर्दे सर्वभयङ्करे सर्वदुःख हरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदेवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोस्तु ते आद्यन्तरचिते देवी आद्यशक्ति महेश्वरी योगजययोगसम्भृते महालक्ष्मी नमस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी ी जगन्मातन महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे ते नारालङ्कारभूषिते जगत्सिते जगन्मातन् महालक्ष्मी नमोस्तु ते महालक्ष्मीष्टं स्तोत्रं जगपटे भक्तिमानः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनि द्विकालं यः पठे नित्यं यं धनो धन्यसमृता त्रिकालं यः पठे नित्यं महाशत्रुर्विशनम् महालक्ष्मीभे नित्यं प्रसन्ना वरदाक्षिभा